उच्यते न स भूयो हि जायते। य एषोक्षण इत्यादिना प्रवृत्तिम् इत्यवसीयते। य एष इति नाम श्रुत्योः प्रकटपरामर्शित्व स्वाभाव्यात् अपि तथा अवसीयते। एवं च कथं यः अक्षपुरुषः परमेश्वराद अन्य इति कोटेः उत्थानं परमेश्वरादन्यश्च भवन् अयं वक्ष्यमाण पूर्वपक्षानुसारेण जीवः प्रतिबिम्बो वा स्यात्। तत्कथमपि जीवः न प्रतिबिम्बः अक्षपुरुषः न भवितुम् अर्हति, नोभयथापि सङ्गच्छति। न हि परमेश्वर पक्षे श्रुतिलिंगवाक्य प्रकरणवत् जीवपक्षे प्रतिबिंबपक्षे वा श्रुतिलिंगादिषु किंचिदपि प्रमाणं शंकास्पदमस्ति। अक्षिस्त्व लिंगमस्ति इति चेत् न। तो अक्षिस्तत्वं तु लिंगम् अक्षिस्तत्वम् एव लिंगं स्यात् इति चेत् न। यच्चक्षुषि तिष्ठन् य एतो ईशोऽन्तरिक्षणि पुरुषो दृश्यते सैव तत्साम तदुक्तं तत्यजुः तद्ब्रह्म इत्यादि श्रुत्यन्तरेषु परमेश्वरविपि श्रुत्यत्वेन साधारणत्वात्। अंत बॉबी भट्टाजी ना देता। यच्चक्षुषि तिष्ठन् य एषोऽन्तरिक्षणि पुरुषः दृश्यते सैव तत्साम तदुक्तं तद्यजुस्तद्ब्रह्म इत्यादि श्रुत्यन्तरेषु परमेश्वरेऽपि श्रुतत्वेन साधारणत्वात्। तस्मात् अनुपपन्नोऽयं संशयः यत् दक्षिणेक्षिणि पुरुषः जीवः इति संशयः अनुपपन्नः। नवतत्त्वादिलक्षण इति संशये सिद्धान्तकूटेर्बीजोपन्यासः। यदि केवलं दक्षिणेक्षिणिपुरुष एव स्यात् तर्हि तु शोभनं जीवः वा ईश्वरः वा पुरुषः वा तत्र बृहदारण्यके एतेषां माध्यन्दिनीयानां पुरुष अक्षिविद्यायां तु पुरुषः भवति। एषोक्षिणि पुरुषः दृश्यते। तत्र पुरुष एव सर्वव्यापकः अपि पुरुषः दक्षिणेक्षिणि सर्वाधिकम् उपलभ्यते। अत एव तत्र पुरुष एव। किन्तु तस्माद् अनुपपन्नोऽयं संशय इति उच्यते अमृतत्वादिलक्षण इति संशये सिद्धान्तकूटेर्बीजोपन्यासः। तो किं सिद्धान्तितम् एतदमृतमभयम् एतद्ब्रह्मेति अक्षन्तर्श्रूयमाण एतद् अमृतम् अभयम् एतद् अमृतम् अभयम् एतद् ब्रह्मेति तत्सर्वं जीवविषये तु न वक्तुं शक्यते। एतदमृतमभयम् एतद् ब्रह्मेति तो जीवविषये न भवति। अतः एव यथा पूर्वपक्षकूटेः यथा च अक्ष्याधारत्वं परमेश्वरात् व्यावृत्तम् अमृतत्वादीनां प्रतिबन्धी भवितुं क्षमं न भवति। तथा ये प्रतिबन्धी इति प्रतिबन्धी इति पदं समीचीनं प्रतीयते। तथा अनुपदमेव पूर्वपक्षोपपादनेन स्पष्टीकरिष्यामः। यथा च अक्ष्याधारत्वं परमेश्वरात् व्यावृत्तम् अमृतत्वादीनां प्रतिबन्धी भवितुं क्षमं च भवति। प्रतिबन्धी प्रतिबन्धी वा शर्ममावर्ग प्रतिबंधी एव स्यात् आचार्य। ये दकारः अत्र धकारः स्यात् चेत् अर्थः स्पष्टतरः प्रतिभाति। एवं प्रतिबंधी शब्दस्यापि कुत्रचित् प्रयोगः दृश्यते। बन्धः प्रतिबन्धः प्रतिबन्धी भवितुं प्रतिपक्षी इत्यर्थः च प्रतिबंधी पक्षी इत्यर्थः। अयमाशयः अक्ष्याधारत्वं स्वमेव प्रतिष्ठस्य परमेश्वरस्य मुख्यं तावत् न सम्भवति।
स्वरूप रूप विशेषावच्छेदो अवच्छेदोपाधिकम औपचारिकम संभवत्तपि तदंगीकरण। तो परमेश्वरस्य मुख्यम अत्र लक्षणम इति लिंगम वा इति वाक्यशेषः। यदि अनन्यथा सिद्धम अक्षंत श्रूयमाणस्य परमेश्वरत्वतमकं श्रुतिलिंगादिषु किंचिदिह जागृयात् न तु एतदस्ति। आत्मब्रह्मश्रुत्योः संशयत् वामत्वादिगुणश्रवणस्य चेतिशब्द शिरस्कत्वेन मनोब्रह्म इत्यादिवत् तस्मिन् तद्रूप प्रत्ययपरत्वावगमात् तत् समभिव्याहारेण अमृतत्वादिश्रवणानामपि अनुमात्रपरत्वावगमात्। अमृतत्व अभयत्वयोः मुक्तौ सत्येन सत्वेन श्रवणयोर्भावी व्यवस्था विषयत्वेन उपपत्तेश्च अब्रह्मोपासनायापि उदाहृतफलानां वैवाहिकवरवधूदर्शनेन अभ्युदयवत् वचनबलात् उपपत्तिः। अब्रह्मोपासनाया अपि उदाहृतफलानां तत्र अब्रह्म उपासनायाः अपि उदाहृतफलानां वैवाहिकवरवधूदर्शनेन अभ्युदयवत्। विवाहे सत्यः उदूढायाः और वरस्य च दर्शनेन अभ्युदयः भवति इति केचित्सु प्रसिद्धं। कैश्चित्त्वे तेषा वरवधूः आशिषः अपि आदीयन्ते लोकाचारे। तो केवलं दर्शनम् अपि तेषाम् आभ्युदयिकम् इति वचनबलात् उपपत्तेः। तो अब्रह्मोपासनायाः अपि उदाहृतफलानाम् अब्रह्मोपासनायाः अपि यथोक्तं फलं तत्र भवेदेव। न हि अब्रह्मविदाम् अर्चिरादिमार्गो नास्ति इति नियमः। ये हि उत्क्रान्त्यधिकरणे ये ब्रह्मविदाम् अर्चिरादिमार्गो नास्ति इति नियमः नास्ति। अत्र ब्रह्मवेत्तुः द्विधा भवति उत्क्रमणम्। ब्रह्मज्ञानामुत्क्रमणम् अब्रह्मज्ञानामुत्क्रमणम्। ये केवलम् उपासनामात्रैकशरणाः ते सूर्यमण्डलं भित्त्वा मध्यनाट्या सूर्यमण्डलं भित्त्वा ये अर्चिरादिलोकं प्राप्नुवन्ति। ज्ञानिजीवः अपि ब्रह्मज्ञः अपि अर्चिरादि तत्र सुषुम्नानाड्या अर्चिरादि लोकं प्राप्तुं शक्नोति, किन्तु तावदैक न पर्यवस्यते तेन। ततोपि ब्रह्मलोकं तद् भित्त्वा स्वयं स्वमहिम्नि अवतिष्ठति। तत्र यः सत्यः मुक्तिपक्षे स्वात्मा भेदेन आत्मानम् अभ्युपगतवान् तस्य तु प्रपञ्चे आब्रह्मलोकपर्यन्तेषु काकविष्टावत् तत्नञ्च तुच्छबुद्धिमतः तुच्छबुद्धिमान् बुद्धित्वात् तस्य तत्र लोकेतरेषु गन्तुं तस्य प्रवृत्ति लोकेतराणां प्राप्तिः तस्य तेषु प्रवृत्तिरेण भविष्यति सत्यः मुक्तिपक्षे। उपासना समुच्चय पक्षे तु तत्र गतः ततः निर्विण्णः सन्नपि तेन मार्गेण अर्चिरादि मार्गेण सदु ब्रह्मलोकं प्रयाति एव। तो अब्रह्मविदाम् अब्रह्मवेत्ताः ब्रह्मज्ञ व्यतिरिक्तानाम् अर्चिरादि मार्गेण गमः न भवति इति नियमः नास्ति। अत्र ब्रह्मवेत्ता अर्थात् स्वात्मा भेदेन येन ब्रह्मात्मज्ञानं न प्राप्तं तेऽपि ब्रह्मादिलोके ब्रह्मवित्ते अर्चिरादि मार्गेण यथा किं भवन्ति उपासकानां ये केवलम् उपासना समुच्चयवादिनः यद्वा केवल उपासनावादिनः तेषाम् अर्चिरादिमार्गेण तेषामपि गमनं भवति। ब्रह्मविदामेव पञ्चाग्निविद्योपासकानां तद्य इत्थं विदुः इत्यादिवचनबलेन तदप्युपगमात्। ब्रह्मप्रकरणानुवृत्तिरप्यसिद्धा। प्राणो ब्रह्म इत्यादि मनोब्रह्म इत्यादि सारूप्येण ब्रह्मदृष्टिविधि परत्वात्। तस्य ब्रह्मोपासना परत्वे अग्निवाक्यं य एषोक्षिणी इत्याचार्यवाक्यम् इति वक्तृभेदाद् अग्निविद्यादिभिर्व्यवधानात् य एषोक्षिणी पुरुषः दृश्यते। न च आचार्यस्तु ते गतिं वक्ता इति ब्रह्मोपासना अनवाय्य
आचार्य अन्वय्य आचार्य वक्तव्यशेष श्रवणात् अग्निविद्यानां तदंगत्वात् च न वक्तुभेदाग्नि विद्योपदेशाभ्यां तत् प्रकरणविच्छेदो भवति भवेद इति वाच्यं गत्या विधानमात्रस्य आचार्यवक्तृतया वक्तव्यतया परिशेषित्वेन अचिराद्यविधानस्य तदन्वयलाभिः हानगुणयोराचार्यवक्तव्यत्वेन अपरिशेषिततया यैषोक्षणी इत्यादेः प्रकृति ब्रह्मणि अक्षिस्थान संयद वामत्वादि गुणविधायकत्वेन अन्वया लाभात् अग्निभिरेप एषा सौम्य ते अस्मद् विद्या चात्मविद्या चेति विद्यां निरपेक्षम् उद्दिश्यतया उपसंहृत्य गतिमात्र आचार्येण उपदेष्टव्यम् इति परिशेषिते अपि आचार्यो अग्निउपदिष्टस्य ब्रह्मणो अक्षस्थानं संयदवामत्वादि गुणजातं च अधिकम् उपदेष्टव्यम् अस्ति इत्यालोच्य स्वयं उपदिदेश इति तदन्वय समर्थने अग्नीनाम् अनृतवादित्वस्य अनभिज्ञत्वस्य वा प्रसंगात् यदि आचार्येण सर्वं ज्ञातम् आचार्यादेव अधीता विद्या साधिष्ठं प्रापत तो तत्र किं प्राप्तम् अग्नेः अनाप्तत्वम् अग्निना यदुपदिष्टं तत् कृतक्षमः तो तत्प्रसंगः माभूत् अग्नीनां तत्र अल्पज्ञत्वम् अग्नीनाम् वादित्वस्य अनभिज्ञत्वस्य वा अग्नयः अनृतवादिनः यद्वा अग्निभ्यः तन्न ज्ञातम् आसीत् इति वा प्रसज्येत अपहते पापकृत्यां लोकी भवति सर्वम् आयुरेति योग जीवति नास्यावरपुरुषाः क्षीयन्ते उपवयं तं भुञ्जामो अस्मिश्च लोके अभुष्भिश्चेत्य अविद्यानाम् अग्निविद्यानां फलश्रवणेन प्रकृतिविद्यात्वाभावात् च तो अपहते पापकृत्यां लोकी भवति पापकृत्या अपह्रियते पापकृत्यां व्यपोह्य लोकी भवति पुण्यलोकी भवति आयुरेति योग जीवति योग यावत् जीवति प्रेत्य च तु लोकी ब्रह्मादिलोकेषु लोकान् प्राप्नोति और यावत् जीवति तावत् योग जीवति तत्र स्थिरेण शरीरेण हृष्टेन पुष्टेन वा शरीरेण तावत् सजीवति नास्यावरपुरुषाः क्षीयन्ते तस्य अवरपुरुषाः परपुरुषाः पूर्वजाः अपरपूर्वजा दक्षिणाः ये जीवन्ति तेऽपि न क्षीयन्ते अवरपुरुषाः अग्रिमपुरुषाः न क्षीयन्ते उपवयं तं भुञ्जामो अस्मिश्च लोके अस्मुश्च इति अग्निविद्यानां पृथक्फलश्रवणेन प्रकृतिविद्यात्वाभावाच्च अर्थात अग्निभिः एव यदि अग्नयः अल्पज्ञाः तर्हि ते ताभिः अनृतवादित्वं भवति अग्नीनां तत्र भ्रमादि विप्रलिप्सा इत्यादि दोषः अग्निषु मा भूत् इति कृत्वा अग्निविद्यानां पृथक्फलश्रवणेन अग्निभिः यदुपदिष्टं तस्य फलं पृथक् भवति पृथक्फलश्रवणेन प्रकृतिविद्यात्वाभावाच्च तो अस्मिन् प्रकृतिविद्या तो आचार्यादेव अधिगम्यते तस्य स्वातन्त्र्येण अग्निभिः न तर्हि नोपदिष्टा यतो हि आचार्यादेव विदिता विद्या साधिष्ठं प्रापक उपवयन्तं भुञ्जामो अस्मिश्च लोकेऽस्मिश्च इत्यग्निविद्यानां प्रकृतिश्रवणेन प्रकृतिविद्यात्वाभावाच्च ननु इहाक्षिपुरुषोपन्यासानन्तरम् अर्चिरादिगतिः न प्रकृतिविद् ब्रह्मविद् प्राप्यत्वेन कीर्तिता अक्षिपुरुष उपन्यासानन्तरम् अर्चिरादिमार्गेण ब्रह्मप्राप्तिः यत् प्रोक्तं तत् प्रकृतिब्रह्मविद् प्राप्यत्वेन कीर्तिता न वा ताटस्थ्येन न प्रकृतिब्रह्मविद् प्राप्यत्वेन कीर्तिता न वा ताटस्थ्येन तत् प्रकृतिब्रह्मविद् प्राप्यत्वेन अर्चिरादिगतिः न प्रोक्तम् तद् पुरा प्रोक्तं न चायं नियमः यत् अर्चिरादिमार्गेण
अब्रह्मविदां गतिः न स्यात्। अब्रह्मविदां गतिः तत्र भवति, ब्रह्मविदामपि तत्र गतिः भवत्येव। तद्भवति संस्कारवशात्। वो आप्रायणात् उपासना कृतोपास्ति वेदान्तिनां ये अर्जिरादिमार्गेण ब्रह्मलोकं तत्र ब्रह्मलोकार्थं ब्रह्मलोक प्राप्त्यर्थं येन तपश्चीर्णं यद्वा उपासना विहिता और तदनन्तरं सह भुव उपासना छिद्रेषु यद्वा उपासना समकालिकं तस्य ज्ञानम् उत्पत्ति ब्रह्मलोक पर्यन्तेषु सुखेषु यः निर्विण्णः जातः और तत्र यद्वा तेषु लोकेषु मिथ्यात्व निश्चयदार्ढ्यं यस्य अभूत् तस्य अर्चिरादिमार्गेण गतिः न स्यादिति नास्ति नियमः। स च कामतः अर्चिरादिमार्गेण ज्ञानी जीवः अपि तस्य ज्ञानी जीव इति संज्ञायते। ज्ञानी जीवः अर्चिरादिमार्गेण ब्रह्मलोकं प्राप्यापि तत्र स ब्रह्मलोकसुखेषु तस्य यतो हि पूर्वमेव ततो तत्र नित्यानित्यसञ्जात नित्यानित्यवस्तुविवेकसञ्जात किं भवति सञ्जात दृढ श्रुतत्वपूर्वत्वात् नित्यानित्यवस्तु विवेक सहभुव विवेक द्वारा दृढपूर्वश्रुतत्वात् तस्य तत्र प्राप्ते सति अपि ब्रह्मादिलोकेषु तस्य सकृत्वबुद्धिर्न भवति, तस्मिन् महत्त्वबुद्धिर्न भवति। तो तत्र ब्रह्मलोकं न प्राप्नोति ज्ञानी जीव इति नास्ति नियमः। किन्तु य एवं वेद इति विदम् उपक्षिप्य अथ यदु चैवास्मिन् इत्यादि तत् प्राप्यत्वेन कीर्तितः। तथा च अग्निभिः सोपदिष्ट ब्रह्मविद प्राप्य गतेः आचार्य वक्तव्यत्वेन परिशेषितायाः तेन अक्षपुरुषवित् प्राप्यत्वेन उपदिष्टत्वात् अक्षपुरुषः प्रकृतं ब्रह्म एव इति चेत् मैवम् अक्षपुरुषः यत् प्रकृतं ब्रह्म अर्थात् तत्र अर्चिरादिमार्गेण गत्वा यद् ब्रह्म प्राप्यते तादृशः नास्ति। ये प्रकृतब्रह्म एव तत्र अक्षपुरुषः इति शङ्का स्यात् चेत् तन्न मैवम् आचार्य स्वयमपि विद्यान्तरम् उपदिश्य तदर्थम् अर्चिरादिगतिम् उपदीक्ष्यति इति एतदग्नयो निश्चित्य तत्सर्वम् अनुद्घाट्य यां गतिमाचार्य उपदेक्ष्यति सा प्रत्यक्षब्रह्मविदो अपि इत्यपि अभिप्रायेण आचार्यस्तु ते गतिं वक्ता इति अग्नयो अवोचन्। इति उपादनसम्भवे तन्मात्रम् अवलम्ब्य निरपेक्षतया उपसंहृतायाः बहुविद्यान्तरव्यवहितायाः पुनस्थानगुणविध्यङ्गीकारायोगात् तत्र आचार्यस्तु ते गतिं वक्ता इत्यनेन अग्नीनाम् अनृतवक्तृत्वं न भवति। यतो हि अग्नीनाम् आचार्यव्यतिरिक्तेन केनापि उपदिष्टा विद्यासादिष्टं न प्रापयति। अत एव आचार्यस्ते वक्ता आचार्यष्टे वक्ता मद्गुष्टे वक्ता इत्यादि क्रमेण क्रमशः सर्वान्ते आचार्यस्ते वक्ता इति आचार्य उपदेक्ष्यति प्रकृतब्रह्मविदो अपि इति अभिप्रायेण। प्रकृतब्रह्मकः यत् मद्गुना और वृषभेन अग्निना वृषभेव अग्निः वायुना यत्किमपि उपदिष्टं तत् सावशेषः नास्ति तेषाम् अनृतत्वं यद्वा विप्रलम्बकत्वं। किन्तु यतो हि विद्या आचार्यादेव अधिगता असादिष्टं प्रापयति अत एव सा विद्या तेभ्यः न उपदिष्टा किन्तु आचार्यस्ते वक्ता इति कृत्वा आचार्यम् आचार्य उपदेक्ष्यति। अत एव ब्रह्मविदोऽपि इत्यभिप्रायेण आचार्यस्तु ते गतिं वक्ता। तो दक्षिणेक्षणीयः पुरुषः पुरुषस्य विद्यायाः अपि आचार्यादेव श्रवणं। तो तत्र अस्माकं मण्डलब्राह्मणे तु बहु लिखितं। ये अक्षिविद्या ये किं वद दक्षिणेक्षणी विद्या दक्षिणेक्षणी पुरुषः यः यस्मै उपदिशति स स्वयं प्रतिष्ठा चिह्नः भवति। प्रतिष्ठां वा छिनत्ति अतएव ज्येष्ठपुत्राय और अतीव प्रिय शिष्याय दीयते ततोऽनन्तरं दातुः प्रतिष्ठा छिनति स स्वयं अप्रतिष्ठा भवति और यस्मै अक्षिणविद्या दीयते अक्षविद्या दीयते
स ब्रह्मणि प्रतिष्ठितः जायते। अथैवाचार्याय अपि यस्मै कस्मैचित् न दातव्यम् इति आदेशः वर्तते। तस्माद्धरविद्यादिषु हृदपुण्डरीकाधारस्य एव अक्ष्याधारस्य ब्रह्मत्वे दृढश्रुतिलिङ्गादिप्रमाणाभावात्। यः दहरविद्यायां पुरा यत् अन्तरादित्यादि यद्वा तत्र दहरविद्यायाम् अर्भगौकत्वात् इत्यस्य इति सूत्रस्य व्याख्यानावसरे यः पुरुषः हृदपुण्डरीकं मध्यस्थः पुरुषः स एव अक्षिणीपुरुषः दक्षिणक्षिणीपुरुषः इति वा तस्य ब्रह्मत्वे दृढश्रुति तस्य एकत्वे ब्रह्मत्वे एकत्वे ब्रह्मणि सद्वितीयत्वं न भवति। यः दक्षिणक्षिणीपुरुषः स एव हृदपुण्डरीकाधार तस्यैव हृदपुण्डरीकाधारत्वम् इति अक्षाधारत्वं औपचारिकं नाश्रयणीयम् इति पूर्वपक्षः। जीवपरिग्रहेण तस्य मुख्यतया उपपादन संभवः। यदि जीवः स्वीक्रियते तो तस्य मुख्यतया उपपादनं भवति। अक्षिणी यज्जीवः भवति दक्षिणेक्षिण जीवो हि ब्रह्मश्रितो न ब्रह्मवत् स्वमहिम प्रतिष्ठः। जीवः ब्रह्मश्रितः जीवः ब्रह्मविद् स्वमहिम प्रतिष्ठः न भवति। अत्र एवं जीवभूताय ये एकः राजहंसानंद सरस्वती महाभागानां मण्डलब्राह्मणस्य व्याख्या प्रणीता तदेव वैदुष्यपूर्णं वर्तते। तत्र तद्नूनम् अध्येयं वदामि। ये श्रावणी कर्मणि तु अस्माभिः केवलं मण्डलब्राह्मणम् एव अधीतं। तस्य व्याख्या वर्तते। तस्मिन् जीवभूतः दक्षिणेक्षिणीपुरुषः यः जीवो हि ब्रह्माश्रितो न ब्रह्मवत् स्वमहिम प्रतिष्ठा जिज्ञासितार्थ ग्रहणाय मनसा सह संचरन् रूपादिग्रहण काले मनसोक्षि संयोगे स्वयमपि तत्संयुक्तस्य सन्मुखतया एव भवति अक्ष्याश्रितः। एतेन यच्चक्षुषि तिष्ठन् य एषोऽन्तरिक्षिणी इत्यादि श्रुतिषु ब्रह्मणो अपि अक्ष्याधारत्वं प्रसिद्धम् इति निरस्तम्। जीवस्यापि ब्रह्मणः अपि अक्ष्याधारत्वं यत् एतावता प्रतिपादितं तन्निरस्तं स्वमहिम प्रतिष्ठे तस्मिन् मुख्यस्य तस्य असंभवात्। ब्रह्मणः मुख्यत्वे जीवानां जीवस्य और ब्रह्मणः उभयोः तत्र स्थितिः न सिद्ध्यति। सह भुवा स्थितिः न भवति। अमुख्य परिग्रहस्य च मुख्ये संभवति अयुक्तत्वात्। वस्तुतस्तु ब्रह्मणो हृदपुण्डरीकाधारत्वमेव अस्य अक्षाधारत्वं नास्ति अमुख्यस्यापि प्रसिद्धिः। यः पृथिव्यां तिष्ठन्नित्यादेः अन्तर्यामी ब्राह्मणस्य य एवाधस्तात् सपरिष्टात् आकाशवत् सर्वगतश्च नित्य इत्यादि श्रुत्यन्तरवद् अपरिचिन्नस्य ब्रह्मणः सर्वान् स्यूतिमात्रविषयत्वात् यैषोऽन्तरक्षिणि इत्यादेः प्रकृतविषयवाक्यवद् जीवपरत्वसंभवात् यैषो अन्तरक्षिणी इत्यादेः प्रकृतविषयवाक्यवद् जीवपरत्वसंभवः तत्र कदाचित् वरं स्यात् न च अन्तस्तद्धर्मोपदेशात् इत्यादिकरणे तस्य ब्रह्मविषयत्वं सिद्धम् इति वाच्यम्। तो अन्तस्तद्धर्मोपदेशात् इत्यस्मिन् तस्य ब्रह्मविषयत्वं साधितं। सर्वपापोदयलिङ्गेन आदित्यान्तर्वर्ती एव ब्रह्म नाक्षान्तरवर्ती इति अधिकाशङ्कायाः इहैव निवर्तनीयत्वात्। सर्वो पापोदयलिङ्गेन पापोदय अत्र उदय पाप्मनामुदय नहीं पापेभ्यः उदयति अर्थात् पाप्मना उदयति उद्गच्छति पापान् विहाय परित्यजति तत्र पापोदय अर्थात् कदाचित् तादभिभ्रमेण पापोदय पाप्मनाम् उदयः अत्र नाभिप्रेयते। सर्वपापोदयः इति अस्य अर्थः कथं पापोदयः पाप्मनाम् उदयः वा समीचीनम् अर्थः। यथा आचार्य उच्यते आचार पापमभ्यः उद्गमनं तेषां पाप्नां निवृत्तिरेव अर्थः। ये सर्वपापोदये तु लिङ्गम् एव न भवति। आदित्यान्तर्वर्ती एव ब्रह्म नाक्षान्तरवर्ती इति अधिकाशङ्कायाः
इहैव निवर्तनीयत्वात्। न चोभयत्रापि तत्र जीवादि यदि अक्षन्तरवर्ती पुरुषः आभ्यन्तरवर्ती पुरुषः उभयोः ऐक्यं न स्यात् तर्हि पाप्मना पुष्करपर्ण श्रुतिः अत्र अप्रासङ्गिकी स्यात्। विधूय तत् अन्यत्रापि वर्तते। राहो इव चंद्र इव राहो मुखात् प्रमुक्तः अश्वयरोमानि विधूय विधूय पाप्मा ब्रह्मे लोके और ये छांदोग्य उपनिषदि वर्तते। अश्वैव रोमाणि विधूय चंद्र इव राहो मुखात् प्रमुक्तः विधूय पापानि ब्रह्मलोके जे ये अतितिष्ठति एवं इदानीं सम्यक् न स्फुरति। छान्दोग्येपि एवमेव आशयः। तो तत्र यदि ब्रह्म न स्यात् तो तर्हि पाप्मना उदयः यद्वा पाप्मनां अश्लेषः न सिद्ध्यति। न च उभयत्रापि निर्णयकलिङ्गं तुल्यम् इति शङ्करीयं सर्वपापोदयलिङ्गस्य अन्तरादित्यवर्तित्वेन श्रवणात् तस्य एतस्य तदेव रूपं यदमुष्य रूपं याव अमुष्य गेषणौ तौ गेषणौ यन्नाम तन्नाम इति नाम्नौ ये गेषणश्रुतिः वर्तते। गेषणौ सामगानां गेषणौ सामगाः नामनो अधिदेशात् नामप्रवृत्तिनिमित्तत्वेन सर्वपापोदयो अपि तत्र प्राप्नुयात् इति चेत् न नामादिदेशस्य ये अत्र उदाहरणं दीयते यौ अमुष्य गेषणौ तौ गेषणौ यन्नाम तन्नाम इति नाम्नो अधिदेशात् नाम प्रवृत्ति निमित्तत्वेन सर्वपापोदयोपि तत्र प्राप्नुयात् इति चेत् न नामादिदेशस्य तत्प्रवृत्ति निमित्त प्रापकत्व नियमाभावात् घनसारश्चन्द्रसंज्ञ इत्यादि दर्शनात् पापो सर्वपापोदयलिङ्गेन आदित्यन्तरवर्ति ब्रह्म इति सिद्धौ तन्नाम रूपातिदेश विषयस्य तन्नाम नाम तद्रूपः तत्कार्यकरणक्षमः तत्तुल्यव्यवहारश्च तदाज्ञा परिपालक इति निर्दिष्टस्य संहारकरुद्रस्यैव स्वरसतः ततो भेदप्रतीत्या तस्मिन् ब्रह्मा साधारण सर्वपापोदय व्यतिरेकस्य एव प्राप्तेश्च। तो संहाररुद्रस्यैव स्वरसतः ततो भेद संहाररुद्रस्य स्वरसत एव तत्र संहाररुद्रस्य सर्वसंहारकत्वं न सिद्ध्यति येषां मते, भाष्यकारस्य मते। तो संहारकरुद्रस्यैव स्वरसतः ततो भेदप्रतीत्या ततोः तस्मात् अक्षिणी पुरुषस्य आदित्यान्तरवर्ती पुरुषात् भेदप्रतीत्या तस्मिन् ब्रह्म असाधारण सर्वपापोदय व्यतिरिक्तस्यैव प्राप्तेः च न च सर्वलोककामेश्वरत्वलिङ्गेन तस्य ब्रह्मत्वसिद्धिः। तद् अपरः सर्वलोक पुनः अत्र ये अस्मिन् अन्तस्तद्धर्मोपदेशात् इत्यस्य अस्य पुनः अत्र स्मर्तुमर्हति भवान्। तत्र सर्वत्र सर्वकामेश्वरत्वलिङ्गः सर्वकामेश्वरत्वलिङ्गेनैव तस्य ब्रह्मत्वसिद्धिर्न भवति। सर्वलोककामेश्वरत्वम् ऊर्ध्वानाम् अर्थात् स्वर्गादिलोकानाम् अधस्तनानामपि लोकानां नो चेत् सर्वत्वम् इत्यस्य अर्थः तत्र न सुसङ्गतम्। पातालम् आरभ्य ब्रह्मलोकपर्यन्तानां लोकानां कामेश्वरत्वलिङ्गेन तस्य ब्रह्मत्वसिद्धिः। तल्लिंग तिथेः अक्ष्यादित्यान्तरवर्ति पुरुषद्वयैक्यसिद्ध्यदीदनत्वस्य तत्रैव अधिकरणे दर्शितत्वेन तद्भेदशङ्कायां तदसिद्धेः। अर्थात् सर्वकामेश्वर सर्वलोककामेश्वर लिंगेन ब्रह्मत्वसिद्धिर्न भवति न च सैव ऋक्च तदुक्तं तद्यजुषस्तद्ब्रह्म इति श्रुतेन सारवात्मेन अक्षिपुरुषस्य ब्रह्मत्वसिद्धिः। एता पूर्वपक्षः वर्तते। ऋक्सामाद्यात्मकत्वस्य तैत्तिरीयोपनिषदादिषु मण्डलाभिमानिनि जीवेऽपि प्रसिद्धत्वात् ऋक्सामादि समभिव्यवहारेण तत्र ब्रह्मशब्दस्यापि वेदसामान्यपरत्वौचित्यात्
न च ऋक्साम गेषणत्वेन तस्य तत्सिद्धिः ऋक्सामयोः पृथिव्यादि आत्मकत्वे आत्मकत्वस्यैव तस्यापि अक्षपुरुषे ज्ञानार्थोपपत्तेः एतेन तद्य इमे वीणायां गायन्ति एतन्ते गायन्ति ये धनसनयः ये वीणायां ये गायन्ति एतन्ते गायन्ति एतन् सामं गायन्ति लौकिकदाने अपि अनुवृतत्वं ब्रह्मलिङ्गम् इति शङ्का निरस्ता सर्वाणि हवा इमानि शुभा भूतानि आदित्यमुच्चैः रसन्तं गायन्ति इतिवत् तस्य अर्थवादत्वात् तस्मात् इहाक्षिपुरुषो जीव एव इति युक्तं न च तस्मिन्नुपासकसाक्षात्कारविषये ब्रह्मणि एव दृश्यत्वोक्तिर्नान्वेति इति वाच्यं तस्य प्रथमप्रवृत्त अक्षिस्थत्वलिङ्गानुसारेण ज्ञेयत्वमात्मपरत्वोपविषये मुख्यस्य तस्य सम्भवात् ब्रह्मण्यपि तदसम्भवात् न च पुरुष श्रुतिश्चेतना वाचिनौ न अचेतने प्रतिबिम्बिते संगच्छता इति वाच्यं स एषा इति प्रसिद्धिलिङ्गेन दृश्यत्वलिङ्गेन च सन्दृष्टायाः तस्याः पुरुषप्रतिबिम्बविषयत्वकल्पनोपपत्तिः देवदत्तप्रतिबिम्बिते देवदत्तव्यवहारदर्शनात् एवं जीवः प्रतिबिम्बितो चाक्षुपुरुषः न तु परमेश्वर इति प्राप्ते पूर्वपक्षद्वय व्यावर्तकं सिद्धान्तमाह परमेश्वर एव अत्र उभयत्र जीव एव इति अत्र यः अक्षपुरुषो जीव इति अस्य जीवत्वे द्वे युक्ति दीयते तान् निरस्य अग्रे तानेकैकं कृत्वा निरस्य परमेश्वर एव इति स्थापयिष्यति इति स्थानादिगोपदेशाच्च इत्यस्य अधिकरणव्याख्यायां निरुपाधिक सिद्धान्तमाह परमेश्वर एव भवनम् अति तावता विरमिष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभासे ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थ नमो नारायण स्वामी। अद्य बॉबी भट्टजी नागत सः स्वामी अन्यत्र अस्ति। अच्छा अन्यत्र गत संभवतः पंजाब अच्छा लुधियाना आगतः